दशकम् पन्त्रण्ड वाराहावतारम् स्वायम्भुवो मनुरथो जन सर्गशीलो दृष्ट्वा महीमसमये सलिले निमग्ना स्रष्टारमापशरणम् भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टम् प्रजा सृजति मयवनिर्निमग्ना स्थानं सरोज भव कल्पय तत् प्रजानाम् इत्येवमेष कथितो मनुना स्वयम्भोरम्भोरुहाक्ष तव पादयुगम् व्यजि हा हा विभो जलमहं न्यपिबं पुरस्ताद्या विमज्जतिमहि किमहं करोमि इत्थं त्वदङ्घ्रियुगणम् शरणं यतोऽस्य ना सा सर्वत्र गोविन्द सङ्कीर्तनम् अङ्गुष्ठमात्रवपुरुत्पदित पुरस्ताद् भूयोध कुम्भि सदृशः समजृम्भथास्त्वम् अप्रे तथाविधमुदीक्ष्य भवन्दमुच्चैर्विस्मेरदाम् विधिरगात् सहसूनुभिस्वैः कोसावचिन्त्य महिमा किडिरुत्थितो मे पुडात् किमु भवेद जिदस्य माया इत्थं विचिन्तयति धादरि शैलमात्रः सद्यो भवन् किल जगर्जित खोरखोरम् तं ते जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुर्भवन्दम् नु तत्स्तोत्र हर्षूलमना परिणद्य भूयस्तोयाशयम् विपुलमूर्तिरवादरस्त्वम् ऊर्ध्व परिधूम्रविधूदरो मा ूर्ण प्रतीर्ण जलद परिखूर्णदक्षिणा स्तोत्रमुनीन् शिशिरयन्नवदेधम् अन्तर्जलं कलिशोर्मिमालम् आविश्य भीषणरवेण रवेण रसातलस्थानागम्बयन् वसुमदीमगवेषयस्त्वम् दृष्ट्वाथ दैत्यहदकेन रसातलान्ते संवेशितां छडिदि कूडकिडिर्विभो त्वम् आपातु सुरारिखेडा दंष्ट्राङ्गस्ताङ्गुराङ्गिद इवाधिकपि वरात्मा उत्थूद खोर सलिला जलथेरुदञ्जन् क्रीडा वराहव पुरीश्वर सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दः